इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः रूपलाल शर्मा। आदौ मुख्य वार्ताः। मेघालये अश्च नागालैण्डे निर्वाचन प्रचारः जवेन प्रचलति। भाजपेति दलस्य वरिष्ठ नेता केन्द्रीय गृहमन्त्री श्री अमित शाह मेघालये जनसभां सम्बोधितवान्। प्रधानमन्त्री श्री नरेन्द्र मोदी अद्य नवदेहल्यां इकोनॉमिक टाइम्स ग्लोबल इति वाणिज्य समवायं सम्बोधयति। मणिपुरेण अद्यारभ्य वैश्विक व्यापार समुदायाय G20 संवाद मंचस्य आतिथ्यं प्रदीयते। बेंगलुरु नगरे आयोजितायाः पञ्चदिवसीय विशाल एयरो इंडिया शो इति वायु प्रदर्शन्याः समापनम् अद्य भविष्यति। अपि च क्रीडा वार्तायां बॉर्डर गवास्कर क्रिकेट निकष स्पर्धा श्रृंखलायाः द्वितीय स्पर्धायाः प्रथमे दिने ऑस्ट्रेलिया दलेन 63,200 धावनांकाः समर्जिताः। अथ वार्ताः विस्तरेण। मेघालये अश्च नागालैण्डे निर्वाचन प्रचारः जवेन प्रचलति। भाजपेति दलस्य वरिष्ठ नेता अथ केन्द्रीय गृहमन्त्री श्री अमित शाह मेघालयस्य पश्चिम गारो पर्वतीय मण्डलस्य गारोवाडा जनपदे जनसभां सम्बोधितवान्। स उक्तवान् यत् भाजपा दलं राज्ये भ्रष्टाचार मुक्त पारदर्शी शासनार्थं प्रतिबद्धमस्ति। गृहमन्त्री उक्तवान् यत् नेशनल पीपुल्स पार्टी सर्वकारस्य कुशासनेन अथ भ्रष्टाचारेण मेघालयस्य स्थितिः दूषिता वर्तते। तेनोक्तं यत् यदि भाजपा सर्वकारः सत्तां प्राप्नोति तर्हि उच्चतम न्यायालयस्य सेवानिवृत्त न्यायाधीशस्य अध्यक्षतायां भ्रष्टाचारस्य सर्वेषां प्रकरणानां अन्वेषणं विधास्यते। श्री अमित शाह उक्तवान् यत् प्रधानमन्त्रिणा श्री नरेन्द्र मोदिना उग्रवादी अथ च चरमपन्थी समूहै सह सफलवार्तां कृत्वा पूर्वोत्तर राज्येषु शान्ति स्थापनं कृतम्। अवधेयमस्ति यत् राज्यस्य षष्टि विधानसभा स्थानेभ्यः फरवरी 27 दिनांके मतदानं भविष्यति। अन्यत्र नागालैण्डे अपि फरवरी 27 दिनांके भविष्यमाण मतदानाय प्रचारकार्यं वेगेन प्रचलति। भाजपा दलस्य केन्द्रीय विधि न्यायमन्त्री श्री किरण रिजिजुः, केन्द्रीय जलमार्ग मन्त्री सर्वानन्द सोनोवालः, भाजपेति दलस्य राष्ट्रिय महासचिवः बीएल संतोषः च मुख्य प्रचारकरूपेण अद्य नागालैण्डस्य विभिन्न भागेषु प्रचारकार्यं कृतवन्तः। प्रधानमन्त्री श्री नरेन्द्र मोदी अद्य नवदेहल्यां इकोनॉमिक टाइम्स ग्लोबल वाणिज्य समवायं सम्बोधयिष्यति। प्रधानमन्त्री नरेन्द्र मोदी अद्य नवदेहल्यां तत्र शिखरसम्मेलनं अपि सम्बोधयति। द्विदिवसीयस्य शिखरसम्मेलनस्य आयोजनं प्रतिवर्षं इकोनॉमिक टाइम्स इत्यतेन समूहेन क्रियते। शिखरसम्मेलनेऽस्मिन् विचारकाः, नीतिनिर्धारकाः, शिक्षाविशेषज्ञाः, वाणिज्यविशेषज्ञाः च भागं गृह्णन्ति। अस्मिन् शिखरसम्मेलने 40 सत्रेष् व्यापारजगतः 200+ विशेषज्ञाः भागं गृह्णन्ति। त्रिपुरायां ह्यः 60 विधानसभा स्थानानां कृते 87.63% मतदानम् अभवत्। त्रिपुरायाः मुख्य निर्वाचनाधिकारी किरण गित्ते उक्तवान् यत् विधानसभा निर्वाचनेष् राज्येण निरन्तरं उच्चतम मतदान प्रतिशतं तत्र समर्जितम्। सः उक्तवान् यत् मतदानं सम्पूर्णरूपेण हिंसामुक्तम् आसीत्। श्री गित्तेवर्यः लोकतन्त्रस्य सशक्तिकरणाय राज्यस्य नागरिकेभ्यः धन्यवादान् समर्पितवान्। संस्कृतवार्तायाः संस्करणम् इदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इति अत्र अथ न्यूज ऑन एआईआर चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। संयुक्तराज्यामेरिकया एकः प्रस्तावः पारितः येन स्पष्टीकृतं यत् अरुणाचलप्रदेशराज्यं भारतस्य अभिन्न अंगं वर्तते। अथ संयुक्तराज्यामेरिकया भारतस्य संप्रभुतायाः क्षेत्रीय अखण्डतायाश्च समर्थनं क्रियते। प्रस्तावमाध्यमेन संयुक्तराज्यामेरिका वास्तविक नियन्त्रणरेखायाः यथास्थितिं परिवर्तयितुं चीनदेशेन कृत सैन्यबलस्य दुरुपयोगस्य निन्दामपि अकरोत्। बेंगलुरु नगरे आयोजितायाः पञ्च
दिवसीय विशाल एरो इंडिया शो इति वायु प्रदर्शिन्याः समापनम् अद्य अभवत्। अस्मिन् विशाल कार्यक्रमे 98 देशाः भागं गृहीतवन्तः। देशविदेशेभ्यः 370 मुख्य कार्यकारी अधिकारिणः, 32 देशानां रक्षामन्त्रिणः, 29 देशानां वायुसेना प्रमुखाः, भारतीय समकक्ष अधिकारिभिः सह विचार विमर्शं कृतवन्तः। फिजी इत्यस्य नाडी मध्ये अद्य प्रातः 12 हिन्दी विश्व हिन्दी सम्मेलनं सम्पन्नम्। फिजी इत्यस्य उपप्रधानमन्त्री बिमाद प्रसादः, विदेशमन्त्री डॉ एस जयशंकरः, विदेशराज्यमन्त्री वी मुरलीधरनः, गृहराज्यमन्त्री अजय मिश्रः च समापन समारोहं सम्बोधितवन्तः। त्रिदिवसीय सम्मेलनस्य आयोजनं फिजी सर्वकारस्य सहयोगेन विदेशमन्त्रालयेन कृतम्। सम्मेलनस्य मुख्यविषयः हिन्दीभाषायाः पारम्परिक ज्ञानाधारेण कृत्रिम ज्ञानतन्त्रस्य अर्थात् आर्टिफिशियल इंटेलिजेंस इत्यस्य विकासः इत्यासीत्। एतं विषयम् अतिरिच्य 10 अन्यानि अपि समानान्तर सत्राणि तत्र आयोजितानि। विश्व हिन्दी सम्मेलने 50 देशानां प्रतिनिधयः भागं गृहीतवन्तः। गुजरात राज्ये अद्य सुजलाम सुफलाम जलाभियानस्य 6th चरणं आरब्धम्। मुख्यमंत्री भूपेन्द्र पटेलः गांधीनगरस्य खोरज इत्यत्र राज्यव्यापी सुजलाम सुफलाम जलाभियानस्य शुभारम्भं कृतवान्। अस्य अभियानस्य उद्देश्यं भूजलस्तर वर्धनं तथा च वृष्टिजलस्य अधिकाधिक उपयोगः वर्तते। अभियानमिदं 4.1 शतदिनं यावत् मई मासस्य 31 दिनांकं यावत् प्रचलिष्यति। त्रिपुरा राज्ये 6th विधानसभा आसनेभ्यः शान्तिपूर्णरीत्या मतदानं सम्पन्नम्। 28 लक्ष मतदातृषु 81% मतदातारः विधानसभा निर्वाचनार्थं स्वमताधिकारस्य प्रयोगं कृतवन्तः। प्रायः 37.3 शतोत्तर मतदान केन्द्रेषु 22 महिलाः समेत्य 59.2 शत प्रत्याशिभ्यः मतदानं जातम्। तत्रैव सर्वैः राजनैतिक दलैः मेघालय नागालैण्डयोः नैर्वाचनिक प्रचारः तीव्रीकृतः। एतयोः राज्ययोः मतदानम् अस्मिन् मासे 27 दिनांके भविष्यति इति तत्र सूचना वर्तते। बॉर्डर गवास्कर क्रिकेट निकष स्पर्धा श्रृंखलायाः द्वितीया स्पर्धा नवदेहल्याः अरुण जेटली क्रीडांगणे भारत ऑस्ट्रेलिया दलयोर्मध्ये भवति। ध्यातव्यमिदं यत् प्रथमा स्पर्धा भारतीय दलेन विजिता आसीत्। भारतीय कन्दुक क्षेपकेषु रविन्द्र जडेजाः, अश्विनः, मोहम्मद समी च क्रीडकान् बहिष्कर्तुं साफल्यं प्राप्तवन्तः। मोहम्मद शमिना 4 क्रीडकाः, रविन्द्र अश्विनीभ्यां च 3 क्रीडकाः बहिष्कृताः। अवधेयं यत् भारतीय दलेन प्रथम निकष क्रिकेट स्पर्धा विजिता वर्तते। अतः एव भारतीय दलम् 1-0 अग्रे अस्ति। केन्द्रीय गृहमन्त्री अमितशाह नवदेहल्यां देहल्या आरक्षि बलस्य 67वें स्थापना दिवस कार्यक्रमं सम्बोधयन् उक्तवान् यत् भारतीय दण्ड संहितायां दण्ड प्रक्रिया संहितायां चापि साक्ष्या अधिगमे परिवर्तनं करिष्यते। प्रशासनम् आन्तरिक सुरक्षां सुदृढीकर्तुं कार्यं करिष्यति। अवसरे अस्मिन् असौ उक्तवान् यत् पासपोर्ट इति पारपत्रा आवेदकेभ्यः आभासीय पटले सत्यापन सौविध्यस्य शुभारम्भः जातः। अनेन नागरिकेभ्यः 5 दिवसाभ्यन्तरे पारपत्राय आरक्षि सत्यापन प्रमाणपत्रं प्राप्तुं सहायता भविष्यति। मुख्यवार्ताः पुनरेकवारम्। मेघालय अस्य नागालैण्डे निर्वाचन प्रचारः जवेन प्रचलति। भाजपा दलस्य वरिष्ठ नेतारः तत्र प्रचार कार्यं कुर्वन्ति। प्रधानमन्त्री श्रीनरेन्द्र मोदी अद्य नवदेहल्याम् इकोनॉमिक टाइम्स ग्लोबल इति वाणिज्य समवायं सम्बोधयति। मणिपुरेण अद्यारभ्य वैश्विक व्यापार समुदायाय G20 संवाद मञ्चस्य आतिथ्यं प्रदीयते। बेंगलुरु नगरे आयोजितायाः 5-दिवसीय विशाल एरो इंडिया शो इति वायु प्रदर्शन्याः समापनम् अद्य भविष्यति। अपि च बॉर्डर गवास्कर क्रिकेट प्रतिस्पर्धायां तत्र ऑस्ट्रेलिया दलेन 200 धावनांकाः समर्जिताः इति वार्ताः।